एवं चतुर्दश जगन्मयताङ्गतस्य पाताळमीश तव पादतलं वदन्ति पादोर्ध्वदेशमपि देवरसातलं ते गुल्फद्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमथो सुतलं च जानू किञ्जोरुभागयुगलं वितलातले द्वे क्षोणीतलं जघनमम्बरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे एवं चतुर्दशजगन्मयतां गतस्य पाताळम् ईश तव पादतलं वदन्ति पादोर्ध्वदेशम् अपि देव रसातलं ते गुल्फद्वयं खलु महातलम् अद्भुतात्मन् जङ्घे तलातलम् अथो सुतलं च जानू किञ्च ऊरुभागयुगलं वितलातले द्वे क्षोणीतलं जघनम् अम्बरम् अङ्गनाभिः वक्षः च शक्रनिलयः तव चक्रपाणे।